प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। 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 प्रियं गूकलिकाश्यामं
रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणा प्रतिमं बुधं
सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं
तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं
प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं
रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं प्रियं गूकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यमे सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्।